वेदसारशिवस्तव पशूनां पतिं पापनाशं परेशं गजेन्द्रस्य कृतिं वसानं वरेण्यं जटाजूटमध्ये स्फुरताङ्गवारिं महादेवमेकं स्मरामि स्मरारिं महेशं सुरेशं सुरारातिनाशं विभुं विश्वनाथं विभुत्यङ्गभूषं त्रिनेत्रं सदानन्दमीडे प्रभुं पञ्चवक्रं गिरीशं गणेशं गले नीलवर्णं गवेन्द्राधिरूढं गणातीतरूपं भवं भास्वरं भस्मना भूषिताङ्गं भवानी कलत्रं भजे पञ्चवक्त्रं शिवाकान्तशम्भो शशाङ्कार्धमौले महिषानशूलिन् जटाशूटधारिन् त्वमेको विश्वरूप प्रसीद प्रसीद प्रभो पूर्णरूप परात्मानमेकं जगद्बीजमाद्यं निरीहं निराकार ॐकारवेद्यं यतो जायते पाल्यते येन विश्वं तमीशं भजे लीयते यत्र विश्वम् न भूमिर्नचापो न चापो, न चाकाशमास्ते न तन्द्रा न निद्रा न, न, न ग्रीष्मो न शीतं न देशो न वेशो। न यस्या स्विमूर्तिस्विमूर्तितमीडे अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां तुरीयं तमपारमाद्यन्त प्रपद्ये परं पावनं द्वैतहीनं नमस्ते नमस्ते विभो विश्वमूर्ते नमस्ते नमस्ते चिदानन्दमूर्ते नमस्ते नमस्ते तपोयोगम्य नमस्ते नमस्ते श्रुतिर्ज्ञानगम्य प्रभुशूलपाणि विश्वनाथ महादेव शम्भो महेश त्रिनेत्र शान्त स्मरारे पुरारे त्वदन्यो वरेण्यो नमान्यो न गण्यः शम्भो महेश करुणामयशूलपाणे गौरीपते पशुपते पशुपाशनाशिन् काशीपते करुणया त्वं हंसि पासि विदधासि महेश्वरोऽसि त्वत्तो जगद्भवति देव त्वय्येव तिष्ठति जगन्मृडविश्वनाथ त्वय्येव गच्छति लयं जगदे तदीश लिङ्गात्मकं हरचराचरविश्वरूपिं लिङ्गात्मकं हरचराचरविश्वरूपिम् इति श्रीमच्छङ्कराचार्यकृतौ वेदसारशिवस्तव सम्पूर्णम्